संकष्टहरगणेशाष्टकम्। ॐ अस्य श्रीसंकष्टहरस्तोत्रमन्त्रस्य श्रीमहागणपतिर्देवता संकष्टहरणार्थे जपे विनियोगः। ॐ ओंकाररूपं त्र्यहमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतनीलं कलयति मनसस्तेजसिन्धूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरेन्द्रेण संगं गं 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 गणेशं गजमुखमभीतो व्यापकं चिन्तयन्ति। वं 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 विघ्नराजं भजति निजभुजे दक्षिणेन्यस्तशुण्डं क्रं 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 क्रोधमुद्रादलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वा निषेव्यं धं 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 धारयन्तं धनतमतिमयं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपतिगतं व्याप्नुवन्तं दिगन्तान् क्लीं क्लीं क्लीङ्कारनाथं गलितमदमिलल्लोलमत्तालिमालं ह्रीं ह्रीं ह्रीङ्कारपिङ्गं सकलमुनिवरध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं। लौं लौं लौङ्कारमाद्यं प्रणममयमियं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 डामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरा बाह्यमध्यन्तरं च। ॐ ॐ ॐ हेमवर्णं श्रुतिगुणितगणं शूर्पकर्णं कृपालुन्धेयं सूर्यस्य बिम्बं हरसि च विलसत्सर्पयज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तैर्ठ ठ ठ ठ सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणित महिमाधारमीशं प्रपद्ये। पूर्वं पीठं त्रिकोणं तदुपरि रुचिरं षट्कपत्रं पवित्रं तस्योर्ध्वं शुद्धरेखा वसुदलकमलं वा स्वतेजश्च तस्रं मध्ये हुंकारबीजं तदनु भगवतः स्वाङ्गषट्कं षडस्रे अष्टौ शक्तिश्च सिद्धिर्बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दशदिशविदिता वाद्वजाल्यः कपालं तस्य क्षेत्राधिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यैः नैवेद्यैर्मोदकानां स्तुतियुत विलसद्गीतवादित्रणाद्यैः राजानस्तस्य भृत्या इव युवति कुलं दासवत्सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता जयति च सदने किङ्कराः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी द्यूतवादेऽपि वीरो यस्येषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः इति संकष्टहर श्रीगणेशाष्टकस्तोत्रं सम्पूर्णम्।